वराह उवाच नमस्ते पुण्डरीकाक्षा नमस्ते मधुसूदन नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं नमामि पुण्डरीकाक्षम् विद्या विद्यात्मकं विभुम् आदिदेवं महादेवं वेदवेदाङ्गपारगम् गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणम् सहस्रशीर्षिणं देवं सहस्राक्षं महाभुजम् जगत्संव्याप्य तिष्ठन्तं नमस्ये परमेश्वरम् शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनं नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनम् शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनम् भावाभावविनिर्मुक्तम् नमस्ये सर्वगम्हर्यम् न अन्यत् प्रपश्यामि व्यतिरिक्तं त्वयाच्युता च्युता तन्मयं च प्रपश्यामि सर्वमेतच्चराचरम् इति श्रीवराहपुराणे षष्ठोऽध्याये श्री पुण्डरीकाक्षस्तोत्रम् वराह उवाच नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदना नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं नमामि पुन्दरीकाक्षं विद्याविद्यात्मकं विभुम् आदिदेवं महादेवं वेदवेदाङ्गपारगं गम्भीरं सर्वदेवानां नमस्येवारिजे क्षणम् सहस्रशीर्षिणं देवं सहस्राक्षं महाभुजम् जगत्सं व्याप्य नमस्ये परमेश्वरम् शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनम् नीलमेघप्रतीकाशम् नमस्ये चक्रपाणिनम् शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनं भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिम् न अन्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वया तन्मयं च प्रपश्यामि सर्वमेतच्चराचरम् इति श्रीवराह पुराणे षष्ठोऽध्याये श्रीपुण्डरीकाक्षस्तोत्रम् वराह उवाच श्री नमस्ते पुण्डरीकाक्षा नमस्ते मधुसूदन नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं, नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम् आदिदेवं महादेवं वेद वेद पारगं। गंभीरं सर्वदेवानाम् नमस्ये वारिजेक्षणम् सहस्रशीर्षिणम् देवं सहस्राक्षं महाभुजम् जगत्संव्याप्य तं नमस्ये परमेश्वरम् शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनं नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनम् शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनं भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिम् नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युता तन्मयं च प्रपश्यामि सर्वमेतच्चराचरम् इति श्रीवराहपुराणे षष्ठोऽध्याये श्रीपुण्डरीकाक्षस्तोत्रम्